त्रिदणं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैः बिबपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं महादानं तिलपर्वतकोटयः కాంచనం శలదాన ఏకబీవం శివార్పణం కాశీక్షేత్ర నివాసం దర్శనం ప్రయాగే మాధవం దృష్ట్వాం శివార్పణం ఇందువారే వ్రతం స్థితి నిరాహారో మహేశ్వర नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणं रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानं एकबिल्बं शिवार्पणम् अखण्डबिल्बपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणां तटाकं दशकूपयो यज्ञकोटिसहस्रस्य एकबिल्वं सिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एक बिल्वं बिल्वानां दर्शनं पुण्यम् स्पर्शनं पापनाशनम् अघोरपापसंहारम् एक बिल्वं सहस्रवेदपाठेषु అనేక ఏక బిల్వం శివార్పణం అన్నదానస్రేషు సహస్రోపనయనంత అనేక జన్మ ఏక బిల్వం శివార్పణం బిల్వాస్తకమిదం పుణ్యం య